स्वामी शरणं श्री गुरु शरणं श्री गणेशाय नमः। स्वामी ओम भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं। यन्नामस्मरणं दैन्यं पापं तापश्च नश्यति भीतिग्रहाति दुःस्वप्नं दत्तात्रेयं नमामि तं। दद्रूकस्फोटकुष्ठादि महामारी विशूचिका न्यश्यन्त्यं नेऽपि रोगाश्च दत्तात्रेयं नमामि तं। संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तं। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं। त्रिविधोत्पातशमनं विधिधरारिष्टनाशनं यन्नाम क्रूरमिष्णघ्नं दत्तात्रेयं नमामि तं। वीर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् न्यश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं। यच्चिष्यत्स्मरणात् सद्यो गतनष्टादिलभ्यते य ईशत्सर्वतस्त्राता दत्तात्रेयं नमामि तं। जयलाभयशः कामदातुर्दत्तस्य स्तवं भोगमोक्षप्रदस्येमं पठेत दत्तप्रियो भवेत्। श्री गणेशाय नमः। स्वामी ओम भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं। यन्नामस्मरणं दैन्यं पापं तापश्च नश्यति भीतिग्रहाति दुःस्वप्नं दत्तात्रेयं नमामि तं। दद्रूकस्फोटकुष्ठादि महामारी विशूचिका न्यश्यन्त्यं नेऽपि रोगाश्च दत्तात्रेयं नमामि तं। संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तं। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं। त्रिविधोत्पातशमनं विधिधरारिष्टनाशनं यन्नाम क्रूरमिष्णघ्नं दत्तात्रेयं नमामि तं। वीर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् न्यश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं। यच्चिष्यत्स्मरणात् सद्यो गतनष्टादिलभ्यते य ईशत्सर्वतस्त्राता दत्तात्रेयं नमामि तं। जयलाभयशः कामदातुर्दत्तस्य स्तवं भोगमोक्षप्रदस्येमं पठेत दत्तप्रियो भवेत्। श्री गणेशाय नमः। स्वामी ओम भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं। यन्नामस्मरणं दैन्यं पापं तापश्च नश्यति भीतिग्रहाति दुःस्वप्नं दत्तात्रेयं नमामि तं। दद्रूकस्फोटकुष्ठादि महामारी विशूचिका न्यश्यन्त्यं नेऽपि रोगाश्च दत्तात्रेयं नमामि तं। संगजादेशकालोत्था अपि सांक्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तं। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं। त्रिविधोत्पातशमनं विधिधरारिष्टनाशनं यन्नाम क्रूरमिष्णघ्नं दत्तात्रेयं नमामि तं। वीर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् न्यश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं। यच्चिष्यत्स्मरणात् सद्यो गतनष्टादिलभ्यते य ईशत्सर्वतस्त्राता दत्तात्रेयं नमामि तं। जयलाभयशः कामदातुर्दत्तस्य स्तवं भोगमोक्षप्रदस्येमं पठेत दत्तप्रियो भवेत्। श्री गणेशाय नमः। स्वामी ओम भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं। यन्नामस्मरणं दैन्यं पापं तापश्च नश्यति
भीतिग्रहाति दुःस्वप्नं दत्तात्रेयं नमामि तं। दद्रूकस्फोटकुष्ठादि महामारी विसूचिका न्यश्यन्त्यं नेऽपि रोगाश्च दत्तात्रेयं नमामि तं। सङ्गजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तं। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं। त्रिविधोत्पातशमनं विधिधरारिष्टनाशनं यन्नाम क्रूरमिष्णघ्नं दत्तात्रेयं नमामि तं। वीर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् न्यश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं। यच्चिष्यत्स्मरणात् सद्यो गतनष्टादिलभ्यते य ईशत्सर्वतस्त्राता दत्तात्रेयं नमामि तं। जयलाभयशः कामदातुर्दत्तस्य स्तवं भोगमोक्षप्रदस्येमं पठेत दत्तप्रियो भवेत्। श्रीगणेशाय नमः। स्वामी ॐ। भूतप्रेतपिशाच्याद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं। यन्नामस्मरणं दैन्यं पापं तापश्च नश्यति भीतिग्रहाति दुःस्वप्नं दत्तात्रेयं नमामि तं। दद्रूकस्फोटकुष्ठादि महामारी विसूचिका न्यश्यन्त्यं नेऽपि रोगाश्च दत्तात्रेयं नमामि तं। सङ्गजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत्स्मरणतो दत्तात्रेयं नमामि तं। सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं। त्रिविधोत्पातशमनं विधिधरारिष्टनाशनं यन्नाम क्रूरमिष्णघ्नं दत्तात्रेयं नमामि तं। वीर्यादिकृतमन्त्रादि प्रयोगायस्य कीर्तनात् न्यश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं। यच्चिष्यत्स्मरणात् सद्यो गतनष्टादिलभ्यते य ईशत्सर्वतस्त्राता दत्तात्रेयं नमामि तं। जयलाभयशः कामदातुर्दत्तस्य स्तवं भोगमोक्षप्रदस्येमं पठेत दत्तप्रियो भवेत्। जय अनघा दत्तात्रेय।